ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वश्मि सत्यं वश्मि अवत्वमाम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमो शिष्यम् अवपश्चातात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्तो जायते सर्वं जगदं तत्त्वशिष्यति सर्वं जगदं त्वयैलेमेष्वति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिदार्को नलो निलो नभः त्वं चत्वारि कापदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इंद्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चंद्रमा त्वं ब्रह्म भूर्वसरं गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार प्रतः अर्धेनुसीतं तारेण रुद्रम् एकमनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार शांति रूपं बिंदु स्वरूपं नादसंज्ञानं सहिता संधि सैषा गणेश विद्या गणकऋषि निश्चुत गायत्री छन्दः गणपति देवता ओम गणपतये नमः एकदन्ताय विघ्नये वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमकुशिधारिणं रदं च वरदं हस्ते विद्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवासुसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुषितम् आविर्भूत सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनावरः नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः।